उत्थानपादनृपतेर् मनुनन्दनस्य जया बभूव सुरुचिर् नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगदिश् शरणं गता भूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीति सुतोधिरोष्यन् आशिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद् विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारपश्ये दूरं दुरुक्तिमिह तत् स गतो निजाम्भां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षक सन्दृष्ट नारद निवेदित मन्त्रमार्गः त्वाम् आरराध तपसा मधुकाननां ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमना क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत्तपोबलनिरुश्वसिते दिगन्ते देवातितस्त्वम् उदयत् करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमथे पुरस्ताद् आविर्भभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं तम् दृप्त्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिधरेण तथादरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषतास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्वभूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्युचिषित्वयि गते नृपनन्दनोऽसौ आनन्दिताखिल जनो नगरीमुपेतः रे मे चिरं भवदनुग्रह पूर्णकामः ताते गते च वनमादृत राज्यभारः यक्षेण देव निगते पुनरुत्तमेऽस्मिन् यच्चैः स युद्धनिरतो विरतो मनुक्या शान्त्या प्रसन्नहृदयात् धनधादुपेतात् त्वद्भक्तिमेव सुदृढाम् अवृणोन्मकात्मा अन्ते भवत्पुरुषनीत विमानयातः मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालन लोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौ गान्।